सक्तुमिपतित उन्नादित उन्ना सक्तुमिपतित उन्ना पुनन्तः पुनन्तस्तित उन्ना सक्तुमिपतित उन्ना पुनन्ताः सक्तुमिवेति सक्तुम् इमा तित उन्ना पुनन्तः पुनन्तस्तित उन्ना तित उन्ना पुनन्तस्तित उन्नातित उन्ना पुनन्तो यत्र पुनन्तो यत्र यत्र पुनन्तः पुनन्तो यत्र धीरा धीरा यत्र पुनन्तः पुनन्तो यत्र धीराः यत्र धीरा धीरा यत्र यत्र धीरा मनसा मनसा धीरा यत्र यत्र धीरा मनसा धीरा मनसा मनसा धीरा धीरा मनसा वाचं वाचं मनसा धीरा धीरा मनसा वाचं मनसा वाचं वाचं मनसा मनसा वाचमकृता कृतवाचं मनसा मनसा वाचमकृता वाचमकृता कृतवाचं वाचमकृता अक्रतेत्यक्रता अत्रा सखायः सखायोऽत्रात्रा सखायः सख्यानि सख्यानि सखायो त्रात्रा सखायः सख्यानि सखायः सख्यानि सख्यानि सखायः सखायः सख्यानि जानते जानते सख्यानि सखायः सखायः सख्यानि जानते सख्यानि जानते जानते सख्यानि सख्यानि जानते भद्रा भद्रा जानते सख्यानि सख्यानि जानते भद्रा जानते भद्रा भद्रा जानते जानते भद्रेषामेषां भद्रा जानते जानते भद्रेषां भद्रेषामेषां भद्रा भद्रेषां लक्ष्मीर्लक्ष्मीरेषां भद्रा भद्रेषां लक्ष्मीः येषां लक्ष्मीर्लक्ष्मीरेषामेषां लक्ष्मीर्निहिता निहिता लक्ष्मीरेषामेषां लक्ष्मीर्निहिता लक्ष्मीर्निहिता निहिता लक्ष्मीर्लक्ष्मीर्निहिताध्यधिनिहिता लक्ष्मीर्लक्ष्मीर्निहिताधि निहिताध्यधिनिहिता निहिताधिवाचिवात्यधिनिहिता निहिताधिवाची निहितेति निहिता अधिवाचिवाच्यध्यधिवाची वाचीति वाची चत्वारि वाक् वाक् चत्वारि चत्वारि वाक् परिमिता परिमिता वाक् चत्वारि चत्वारि वाक् परिमिता वाक् परिमिता परिमिता वाक् वाक् परिमिता पदानि पदानि परिमिता वाक् वाक् परिमिता पदानि परिमिता पदानि पदानि परिमिता परिमिता पदानि तानि तानि पदानि परिमिता परिमिता पदानि तानि परिमितेति परिमिता पदानि तानि तानि पदानि पदानि तानि विदुर्विदुस्तानि पदानि पदानि तानि विदुः तानि विदुर्विदुस्तानि तानि विदुर्ब्राह्मणा ब्राह्मणा विदुस्तानि तानि विदुर्ब्राह्मणाः विदुर्ब्राह्मणा ब्राह्मणा विदुर्विदुर्ब्राह्मणा ये ये ब्राह्मणा विदुर्विदुर्ब्राह्मणा ये ब्राह्मणा ये ये ब्राह्मणा ब्राह्मणा ये मनीषिणो मनीषिणो ये ब्राह्मणा ब्राह्मणा ये मनीषिणाः ये मनीषिणो मनीषिणो ये ये मनीषिणाः मनीषिण इति मनीषिणाः गुहा त्रीणि त्रीणि गुहा गुहा त्रीणि निहिता निहिता त्रीणि गुहा गुहा त्रीणि निहिता
त्रीणि निहिता निहिता त्रीणि त्रीणि निहिता नन निहिता त्रीणि त्रीणि निहिता निहिता नन निहिता निहिता गजन्ति गजन्ति न निहिता निहिता गजन्ति निहितेति निहिता गजन्ति गजन्ति न गजन्ति तुरीजं तुरीजमिं गजन्ति न गजन्ति तुरीजम् इंगजन्ति तुरीजं तुरीजमिं गजन्ति गजन्ति तुरीजं पाचो पाचस्तुरीजमिं गजन्ति गजन्ति तुरीजं पाचः तुरीजं पाचो पाचस्तुरीजं तुरीजं पाचो मनुष्या मनुष्या पाचस्तुरीजं तुरीजं पाचो मनुष्याः वाचो मनुष्या मनुष्या वाचो वाचो मनुष्या वदन्ति वदन्ति मनुष्या वाचो वाचो मनुष्या वदन्ति मनुष्या वदन्ति वदन्ति मनुष्या मनुष्या वदन्ति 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 इंद्रावरुणासो मनसं सो मनसमिंद्रा वरुणेन्द्रा वरुणासो मनसमतृप्तमतृप्तं सो मनसमिंद्रा वरुणेन्द्रा वरुणासो मनसमतृप्तं सो मनसमतृप्तमतृप्तं सो मनसं सो मनसमतृप्तं राजो राजो तृप्तं सो मनसमतृप्तं राजः अतृप्तं राजो राजो तृप्तमतृप्तं राजस्पोषं पोषं राजो तृप्तमतृप्तं राजस्पोषं राजस्पोषं पोषं राजो राजस्पोषं यजमानेषु यजमानेषु पोषं राजो राजस्पोषं यजमानेषु पोषं यजमानेषु यजमानेषु पोषं पोषं यजमानेषु धत्तं धत्तं यजमानेषु पोषं पोषं यजमानेषु धत्तं यजमानेषु धत्तं धत्तं यजमानेषु यजमानेषु धत्तं धत्तमिति धत्तं प्रजां पुष्टिं पुष्टिं प्रजां प्रजां पुष्टिं भूतिं भूतिं पुष्टिं प्रजां प्रजां पुष्टिं भूतिं प्रजामिति प्रजां पुष्टिं भूतिं भूतिं पुष्टिं पुष्टिं भूतिमस्मासु भूतिं पुष्टिं पुष्टिं भूतिमस्मासु भूतिमस्मासु भूतिं भूतिमस्मासु धत्तं धत्तमस्मासु भूतिं भूतिमस्मासु धत्तम् अस्मासु धत्तं धत्तमस्मासु धत्तं दीर्घायुत्वाय दीर्घायुत्वाय धत्तमस्मासु धत्तं दीर्घायुत्वाय धत्तं दीर्घायुत्वाय दीर्घायुत्वाय धत्तं धत्तं दीर्घायुत्वाय प्रप्रदीर्घायुत्वाय धत्तं धत्तं दीर्घायुत्वाय दीर्घायुत्वाय प्रप्रदीर्घायुत्वाय दीर्घायुत्वाय प्रतिरतं तिरतं प्रदीर्घायुत्वाय दीर्घायुत्वाय प्रतिरतं दीर्घायुत्वायेति दीर्घायुत्वाय प्रतिरतं निरतं प्रप्रतिरतं नो नस्तिरतं प्रप्रतिरतं नः तिरतं नो नस्तिरतं तिरतं नाजुराजुर्नस्तिरतं तिरतं नाजुः नाजुराजुर्नो नाजुः आजुरित्याजुः